मुनित्रयं नमस्कृत्य तदुक्ति परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गत पाठे सवर्णसंज्ञा इत्येका अस्ति। सवर्णसंज्ञा ज्ञातव्या चेत् वर्णानां भेदाः अवगन्तव्याः। वर्णानाम् उच्चारणं, तत्र उच्चारणस्थानानि, तत्सम्बद्धप्रयत्नाः, एते विषयाः ज्ञातव्याः इति उक्तम्। अतः आदौ वर्णानां विषये निरूपणं कृतं, ततः उच्चारणस्थानानि, तेषां निरूपणम् आरब्धम्। गतपाठे अकुहविसर्जनीयानां कण्ठः, एतेषां कण्ठः उच्चारणस्थानम् इति दर्शितम्। एवम् इचुयशानां तालु इत्युक्तम्। ऋटुरषाणां मूर्धा इत्यपि उक्तम्। लृतुलसानां दन्ताः, अयं विषयः गतपाठे न उक्तः। अद्य इतः आरभ्य यानि वाक्यानि सन्ति तेषाम् अर्थं पश्यामः। इदं सर्वं वक्तव्यमस्ति। लृतुलसानां दन्ताः, एतेषां वर्णानां स्थानं दन्ताः इति उक्तम्। लृ अयं कश्चन स्वरवर्णः माहेश्वरसूत्रे अस्माभिः दृष्टः। अ इ उन् ऋ लृक् लृ लृ त थ द थ न तवर्गः लकारः सकारः, एतेषां स्थानं दन्तः। अत्र किं भवति? जिह्वा दन्तं स्पृशति। लृ लृ दन्तमूलं, दन्तः इत्यस्य दन्तमूलस्पर्शः भवति। एवं त थ द ध न एतेषाम् उच्चारणकाले अपि जिह्वाग्रं दन्तमूलं स्पृशति। लकारस्य उच्चारणकालेपि तथैव। किन्तु सकारस्य उच्चारणकाले स्पर्शः न भवति, मध्ये किञ्चित् स्थानम् अवशिष्यते, ततः वायुः निर्गच्छति। स इत्युच्चारणकाले जिह्वाग्रं दन्तमूलं न स्पृशति, समीपं गच्छति, मध्ये वायुः निस्सरति। इत्येवं सकारस्य उच्चारणम्। अतः अन्येषाम् उच्चारणकाले स्पर्शः भवति, अत्र सकारस्य उच्चारणकाले स्पर्शः नास्ति। अग्रिमम् उपूपध्मानीयानाम् ओष्ठौ। उकारः, उ इत्यनेन पवर्गस्य ग्रहणम्। पवर्गः प फ ब भ म। उपध्मानीयः, जिह्वामूलीयः उपध्मानीयः इति पदद्वयं पूर्वम् उक्तम्। उपध्मानीयस्य उच्चारणस्थानम् अपि ओष्ठौ। अत्र द्विवचनं वर्तते, ओष्ठद्वयस्य अपि अपेक्षा अस्ति, अतः द्विवचनम्। प्रथम उदाहरणम् उकारस्य। उकारस्य उच्चारणकाले ओष्ठयोः स्पर्शः न भवति,
किन्तु अत्र चलनं दृश्यते। उ उच्चारणकाले ओष्ठयोः अन्ते स्पर्शः भवति, किन्तु मध्ये उद्घाटितं भवति। ततः प फ ब भ म एतेषाम् उच्चारणकाले ओष्ठयोः स्पर्शः प फ ब भ म सर्वेषाम् उच्चारणकालेऽपि ओष्ठयोः स्पर्शः भवति। उपध्मानीयस्य उच्चारणकाले ओष्ठयोः स्पर्शः न भवति, मध्ये वायुः निर्गच्छति, सम्पूर्णस्पर्शः नास्ति, अत्र वायुः निर्गच्छति। बालकः पठति, बालकः पठति, स्पर्शः नास्ति, वायुः निर्गच्छति इति उपध्मानीयस्य उच्चारणम्। एवञ्च उकारः पवर्गः उपध्मानीयः, एतेषाम् ओष्ठौ स्थानम्। नासिका अनुस्वारस्य इति उक्तम्। अनुस्वारस्य उच्चारणस्थानं नासिका, अर्थात् अन्येषां स्थानानाम् उपयोगः नास्ति। अनुनासिकवर्णानाम् अनुस्वारस्य च अयं भेदः। ङ ङ ङ इत्यस्य उच्चारणकाले कण्ठस्थानमपि वर्तते, नासिकायाः साहाय्यं च स्वीक्रियते। एवं ञ ण न म एतेषाम् उच्चारणकाले कण्ठादिस्थानानि उपयुज्यन्ते, नासिकया अपि वायुः निर्गच्छति, इतः अपि वायुः निर्गच्छति। अतः अनुनासिकः इति कथ्यन्ते, ते वर्णाः अनुनासिकाः इति कथ्यन्ते। किन्तु अनुस्वारस्य उच्चारणकाले नासिका एव स्थानं, नासिका मात्रं स्थानम्। अतः अनुस्वारस्य उच्चारणकाले ओष्ठयोः स्पर्शः भवति, दन्तानां च स्पर्शः भवति, अर्थात् मुखं सम्पूर्णतया पिहितं भवति। मुखात् वायुः न निस्सरति, तत्र चलनं नास्ति, मुखं सम्पूर्णतया पिहितं भवति। नासिकया इतः एव वायुः निर्गच्छति। रामं नासिका मात्रं स्थानम् अनुस्वारस्य। अतः मकारस्य अनुस्वारस्य च उच्चारणे कः भेदः? मकारस्य उच्चारणस्थानम् ओष्ठौ, म ओष्ठयोः स्पर्शः भवति म, किन्तु अनुस्वारस्य उच्चारणकाले ओष्ठयोः चलनं नास्ति। एतावदेव, ओष्ठयोः चलनं नास्ति। अयं मकार अनुस्वारयोः उच्चारणे भेदः। अस्तु, इदानीं पुनः आरम्भतः पश्यामः। किमपि त्यक्तमस्ति चेत् वदामि। अकूह विसर्जनीयानां कण्ठः इत्युक्तम्, एतेषाम् उच्चारणस्थानं कण्ठः। अत्र हकारस्य विषये पूर्वं कश्चन प्रश्नः पृष्टः आसीत्। ब्रह्म इत्यादि उच्चारणं कथम्? तद्विषये उभयथा उच्चारणं दृश्यते। ब्रह्म इत्यपि केचन उच्चारयन्ति, ब्रह्म इति केचन उच्चारयन्ति, किन्तु तद्विषये सिद्धान्तकौमुद्यां कापि चर्चा उल्लेखः वा नास्ति। सः विषयः विशेषेण प्रातिशाख्यग्रन्थेषु चर्च्यते। अतः उच्चारणं वेदे महत्त्वं भजते। अतः वेदोच्चारणकाले एतादृशस्थाने कथम् उच्चारणीयम् इति चर्चाः भवन्ति। तत्र ब्रह्म अर्थात् प्रथमं मकारः ततः हकारः उच्चारणीयः इति चिन्तितम् अस्ति। तद्वदेव उच्चारणीयं भवति। तद्विषये व्याकरणशास्त्रे किमपि न उच्यते, किन्तु कथम् उच्चारणीयम् इति यदि प्रश्नः, तर्हि ब्रह्म इत्येव उच्चारणीयम्। एवं वह्निः ब्रह्म सर्वत्रापि।
इतुय शानां तालु इकारः चवर्गः यकारः शकारः एतेषां तालुस्थानम् अत्र भेदः मया दर्शितः चकारः च छ ज छ ञ एतेषाम् उच्चारणकाले जिह्वायाः स्पर्शः भवति यकारस्य उच्चारणकाले अल्पः स्पर्शः चकारस्य उच्चारणकाले यावान् स्पर्शः तावान् स्पर्शः यकारस्य उच्चारणकाले नास्ति शकारस्य उच्चारणकाले स्पर्शः न भवति मध्ये वायुः निस्सरति ततः ऋटुरषाणां मूर्धा लृतुलसानां दन्ताः उपपद्मानीयानाम् उकारः पवर्गः उपध्मानीयः उपपद्मानीयानाम् ओष्ठौ सर्वत्र कु चु टु इत्यादिना तस्य वर्गस्य ग्रहणं कुत्रापि कवर्गः चवर्गः इति न उपयुक्तं कु इत्युक्तं कु इत्यस्य कवर्गः इत्यर्थः चु इत्यस्य चवर्गः इत्यर्थः एवं टु टवर्गः तु तवर्गः पु पवर्गः ञमाङाणानां नासिका च नासिका अपि इत्यर्थः अर्थात् अन्यानि स्थानानि अपि सन्ति नासिका अपि वर्तते उदाहरणार्थं ङकारस्य उच्चारणं चेत् कंठः नासिका स्थानद्वयम् एवं ञकारस्य उच्चारणं चेत् तालु नासिका स्थानद्वयम् इत्येवं नासिका च नासिका अपि इत्यर्थः एदैतोः कंठतालु ए ऐ अनयोः स्थानद्वयं कंठः तालु ऐ इत्यस्य उच्चारणकाले किञ्चित् स्पष्टतया ज्ञायते स्थानद्वयस्यापि तत्र उपयोगः भवति कंठ तालु ए ऐ द्वयोः ओ दौतोः कंठोष्ठम् ओ पुनः औ अनयोः वर्णयोः अपि स्थानद्वयं कंठः ओष्ठौ ओ ओ कंठ स्थानम् ओष्ठौ द्वयोः अपि अपेक्षा अस्ति ओ औ अनयोः उच्चारणकाले वकारस्य दन्तोष्ठम् दंत ओष्ठ द्वयोः अत्र ओष्ठौ ओष्ठः अधरोष्ठः दन्तं स्पृशति अधरोष्ठः दन्तं स्पृशति व ओष्ठस्य अन्तः दन्तस्य अन्तः अपि स्पर्शः भवितुम् अर्हति बहिः अपि स्पर्शः भवितुम् अर्हति उभयथा अपि उच्चारणं शक्यते व दन्त दन्ताः दन्तानां स्पर्शः अधरोष्ठेन अधः विद्यमान ओष्ठः अधरोष्ठेन क्रियते तदा वकारः जिह्वामूलीयस्य जिह्वामूलं जिह्वामूलीयः इति पूर्वमुक्तं काकः कृष्णः पिकः कृष्णः जिह्वामूलीयस्य उच्चारणस्थानं जिह्वामूलं नाम अत्र वर्तते अत्र कंठस्थानं सामान्यतः वक्तव्यं चेत् काकः कृष्णः कश्चन भेदः भवति किन्तु जिह्वामूलं नाम लघुजिह्वा या दृश्यते तत् स्थानम् इत्येवं वर्णानाम् उच्चारणस्थानानि
अत्र प्रश्नाः सन्ति। गृह्णामि इत्यत्र कथम् उच्चारणम् इति। गृह्णामि गृह्णामि इति न, विशेषेण यत्र अनुनासिकवर्णाः सन्ति, वह्नि, गृह्णामि, ब्रह्म, तत्र आदौ अनुनासिकवर्णः उच्चार्यते, ततः हकारस्य उच्चारणं क्रियते। आह्वयते इत्यत्र तु हकारः प्रथमम् उच्चार्यते, ततः वकारः उच्चार्यते। अनुनासिकवर्णानाम् उच्चारणकाले एतादृशः परिवर्तनं दृश्यते। अस्तु, नासिका अनुस्वारः तत्तु दर्शितम्। नासिकामात्रं स्थानम् अनुस्वारस्य। मुखस्य कण्ठादिस्थानानाम् उपयोगः न भवति। अस्तु, इत्येवम् उच्चारणस्थानानां विषये उक्तम्। उच्चारणम् इत्यत्र अंशद्वयं वर्तते इति मया पूर्वम् उल्लिखितमासीत्। स्थानं पुनः यत्नः, प्रयत्नः। उच्चारणस्थानानि कानि इति दर्शितं। कण्ठः, तालु, मूर्धा इत्यादीनि उच्चारणस्थानानि वर्तन्ते। उच्चारणसम्बद्धः प्रयत्नः अस्ति, सः द्विविधः वर्तते। आभ्यन्तरः यत्नः, बाह्यः यत्नः। आभ्यन्तरः यत्नः, बाह्यः यत्नः। आदौ आभ्यन्तरयत्नस्य विषये वदामि, ततः बाह्ययत्नस्य विषये वदामि, तदा तयोः कः भेदः इति ज्ञायते। आभ्यन्तरयत्नः चतुर्विधः। स्पृष्टः, ईषत् स्पृष्टः, संवृतः इति। सर्वत्र स्पृष्टम् इति कुर्मः। स्पृष्टम्, ईषत् स्पृष्टं, विवृतं संवृतं। सर्वत्र नपुंसकलिङ्गमेव योजयामि, तथैव अस्ति ग्रन्थे। अस्तु, एवञ्च स्पृष्टम्, ईषत् स्पृष्टं, विवृतं, संवृतम् इति चत्वारः यत्नाः, आभ्यन्तरयत्नाः। तत्र वर्गे यानि व्यञ्जनानि सन्ति, क ख ग घ ङ, च छ ज झ ञ, ट ठ ड ढ ण, त थ द थ न, प फ ब भ म, एतेषां स्पृष्टयत्नः। किमर्थं स्पृष्टयत्नः इति चेत्, अत्र स्पृष्ट इत्यस्य स्पर्शः भवति। एतेषां वर्णानाम् उच्चारणकाले जिह्वा तत्तत् स्थानं स्पृशति, अतः स्पृष्टयत्नः। उदाहरणार्थं त, थ, द, थ, न एतेषाम् उच्चारणकाले जिह्वा स्थानं स्पृशति। एवमेव अन्येषां वर्णानाम् उच्चारणकाले अपि क, ख, ग, घ, ङ स्पर्शः भवति। स्पर्शः भवति इति कारणात् एतादृश यत्नः स्पृष्टयत्नः इति कथ्यते। अर्थात् अत्र जिह्वायाः स्थानस्य च सम्बन्धः। यत्नः नाम जिह्वा स्थानयोः सम्बन्धः। जिह्वा स्थानयोः सम्बन्धः क ख ग घ ङ इत्यादीनाम् उच्चारणकाले कीदृशः इति चेत् तत्र स्पर्शः भवति। अतः अयं सम्बन्धः स्पृष्टयत्नः इति कथ्यते। ततः ईषत् स्पृष्टं, य, र, ल, व एतेषाम् उच्चारणकाले स्पर्शः वर्तते,
किन्तु ईषत् स्पर्शः अल्पः स्पर्शः क ख ग घ ङ इत्यादीनाम् उच्चारणकाले यावान् स्पर्शः भवति तावान् स्पर्शः यरलव इत्यादीनाम् उच्चारण एतेषां चतुर्णाम् उच्चारणकाले न भवति। अतः एतेषाम् ईषत् स्पृष्टयत्नः य इति उच्चारयन्ति चेत् अल्पः स्पर्शः अस्ति, किन्तु च इत्यस्य उच्चारणकाले यावान् स्पर्शः तावान् स्पर्शः नास्ति। च ईचूय शानां तालु चकारस्य यकारस्य च तालु एव स्थानं, किन्तु चकारस्य उच्चारणकाले अधिकः स्पर्शः भवति, यकारस्य उच्चारणकाले अल्पः स्पर्शः भवति। अतः ईषत् स्पृष्टं यरलव एतेषाम् ईषत् स्पृष्टयत्नः। ततः विवृतं विवृतम् इत्यस्य स्पर्शः नास्ति। विवारः नाम स्पर्शस्य अभावः। श ष स ह एतेषाम् उच्चारणकाले जिह्वा स्थानानि न स्पृशति। अतः विवृतयत्नः। एवमेव इ उ ऋ ल अनयोः उच्चारणकाले किञ्चित् स्पर्शः भवेत्, तदर्थं कारणमस्ति, किन्तु अन्येषाम् उच्चारणकाले तु स्पर्शः न भवति। ए ऐ ओ औ। अतः एतेषां विवृतयत्नः इति स्वीक्रियते। अकारस्य विषये कश्चन विशेषः अस्ति। विशेषेण व्याकरणे तस्य प्रयोजनम्। अकारस्य संवृतयत्नः इति लिखितमस्ति, किन्तु प्रयोगे इति उल्लिखितम्। अर्थात् अ आ अनयोः यदि उच्चारणं कुर्वन्ति कश्चन भेदः अवगम्यते। अ संवृतं नाम तत्र मुखं संकुचितं भवति, समीपम् आगच्छति। आ इत्यस्य उच्चारणकाले मुखं विस्तृतं भवति। अकारस्य उच्चारणकाले मुखं संवृतं भवति, तत्र समीपम् आगच्छति। आ। अतः आकारस्य उच्चारणकाले विवृतयत्नः। इत्यनेन ह्रस्वः आकारः केवलम्। अत्र प्रायः एवं लिखामि। आ इत्यस्य उच्चारणकाले विवृतयत्नः एव। दीर्घस्य प्लुतस्य च उच्चारणकाले विवृतयत्नः एव। ह्रस्वस्य अकारस्य उच्चारणकाले संवृतः यत्नः, अयं ह्रस्वः। अस्तु, ह्रस्वः। ह्रस्व अकारस्य उच्चारणकाले संवृतयत्नः, दीर्घ अकारस्य आ अथवा प्लुतस्य उच्चारणकाले विवृतयत्नः। किन्तु अत्र प्रयोगे इति लिखितं। प्रयोगे नाम शब्दप्रयोगे। लोके यदा वाक्यानां प्रयोगं कुर्मः, रामः कृष्णः इत्यादौ अ इति उच्चारयामः, अयमेव प्रयोगः। प्रयोगे अकारः संवृतः। किमर्थं प्रयोगे इति लिखितम् इति चेत् व्याकरणे प्रक्रिया अस्ति। प्रक्रिया नाम सूत्राणाम् अन्वयः। उदाहरणार्थं सन्धिः भवति। सन्धिः नाम तत्र अकारः अस्ति, अकारात् परं यदि आकारः वर्तते तदा अत्र सन्धिकार्यं भवति। देव आलय देवालय, अ प्लस् अ आ इति वदामः। इदं सर्वं सन्धिकार्यम्। अत्र सूत्राणाम् अन्वयं कुर्मः। सन्धि प्रकरणं यदा पठामः बहूनि सूत्राणि भवन्ति, सूत्राणाम् अन्वयं कुर्मः। एतस्यैव प्रक्रिया इति नाम, पाणिनेः सूत्राणाम् अन्वयकरणम्।
प्रक्रियाकाले ह्रस्वः अकारः विवृतः इति स्वीक्रियते। प्रक्रियादशायाम् अकारः विवृतम् इत्येव स्वीक्रियते। किमर्थं विवृतम् इति स्वीक्रियते इति यदा वयं प्रक्रियां पठामः तदा वदामि। यदा सन्धिप्रकरणं पठामः तदा तस्य प्रयोजनं ज्ञायते। किन्तु किं स्मर्तव्यम् इति चेत् प्रक्रियाकाले अर्थात् सूत्राणाम् अन्वयकाले अकारस्य विवृतयत्नः, उच्चारणकाले अकारस्य ह्रस्वाकारस्य संवृतयत्नः। अस्तु, भेदः ज्ञातः इति चिन्तयामि। उच्चारणकाले रामः, कृष्णः इत्यादि उच्चारणकाले अकारः संवृतयत्नः अकारस्य। किन्तु प्रक्रियाकाले, प्रक्रियाकालो नाम सूत्राणाम् अन्वयकालः, पाणिनेः सूत्राणाम् अन्वयकरणं प्रक्रियाकालः। प्रक्रियाकाले तु ह्रस्व अकारस्य विवृतयत्नः। किमर्थं विवृतयत्नः इति प्रक्रियां यदा कुर्मः तदानीमेव जानीमः। अतः तदा विवरणं करोमि। आकारादीनां तु सर्वदा विवृतयत्नः एव। दीर्घ आकारस्य कृतस्य सर्वदा विवृतयत्नः एव, तस्य संवृतयत्नः नास्ति। अस्तु, एवञ्च चत्वारः आभ्यन्तरयत्नाः स्पृष्टम्, ईषत् स्पृष्टं, विवृतं, संवृतम् इति। तत्र वर्गे यानि व्यञ्जनानि सन्ति क ख ग घ इत्यादीनि, एतेषां स्पृष्टयत्नः य र ल व चतुर्णाम् ईषत् स्पृष्टयत्नः, स्वराणां ह्रस्व अकारं विहाय सर्वेषां स्वराणां श ष स ह चतुर्णां वर्णानां च विवृतयत्नः, ह्रस्वस्य अकारस्य संवृतयत्नः। प्रक्रियाकाले ह्रस्व अकारस्यापि विवृतयत्नः स्वीकर्तव्यः। अस्तु, तत्र श ष स ह इत्यपि ईषत् श ष स ह एतेषाम् उच्चारणकाले स्पर्शः नास्ति। तत्र वायुः निर्गच्छति, समीपं गच्छति। जिह्वा श इत्यस्य उच्चारणकाले जिह्वा स्थानसमीपं गच्छति, किन्तु न स्पृशति। मध्ये वायुः निर्गच्छति। यदि स्पृशति श इत्यस्य उच्चारणमेव न शक्यते। अतः तत्र स्पर्शः नास्ति। ऋ लृ इत्येतेषां विवृतम् इति स्वीकृतम्। अत्र व्याकरणे स्पृष्टम्, ईशस्पृष्टम् इत्यादीनां प्रयोजनम् अन्यत्। नाम तत्र प्रक्रियार्थम् इदं सर्वम् अपेक्षितम्। उच्चारणमेव, तत्र उच्चारणविषये एव चर्चा कुत्र भवति चेत् शिक्षाग्रन्थेषु भवति। कथम् उच्चारणं, तत्र कः भेदः ऋकारादीनाम् उच्चारणे, ऋकारस्य ऋकारस्य इकारस्य च कः भेदः, एताः चर्चाः शिक्षाग्रन्थेषु भवन्ति। अत्र अयं विषयः व्याकरणशास्त्रे किमर्थम् आनीतः इति चेत् व्याकरणे सूत्राणाम् अन्वयार्थं सवर्णसंज्ञा वक्तव्या। सवर्णसंज्ञा वक्तव्या चेत् एतेषां विषयाणां सामान्यज्ञानम् अपेक्षितम्। अतः सामान्यतः एव सिद्धान्तकौमुद्याम् अयं विषयः निरूपितः। एवञ्च तावदेव मयापि अत्र निरूप्यते। आधिक्येन अत्र विचारः न क्रियते सद्यः। यदि तादृशस्थानं किमपि आगच्छति तदा पुनः चर्चां कुर्मः। अस्तु,
इदानीम् आभ्यन्तरः यत्नः इत्युक्तम्। द्वितीयं बाह्यः यत्नः। बाह्यः यत्नः के इति लिखितमस्ति। विवारः, श्वासः, अघोषः, संवारः, नादः, घोषः इत्यस्ति। इतोपि अल्पप्राणः, महाप्राणः इति वर्तते। एते सर्वेपि बाह्ययत्नाः इति कथ्यन्ते। अत्र बाह्ययत्नाः कथं निर्धार्यन्ते इति चेत् अत्र विवारः इति लिखितमस्ति। विवारः नाम अस्मिन् अत्र उच्चारणं यदा भवति, वायुः यदा निर्गच्छति, ध्वन्युत्पादनं यदा भवति, तदा तत्र विवारः नाम ध्वनिपेटिकायाम् एवम् उद्घाटनं भवति। एवमस्ति चेत् अत्र उद्घाटितमस्ति। भेदः कः चेत् संवारः नाम एवं स्पर्शः भवति सम्पूर्णतया। एकत्र मध्ये उद्घाटनं भवति, अन्यत्र स्पर्शः, सम्पूर्णतया स्पर्शः भवति। अयमेव संवारः विवारः इत्युक्तम्। एकत्र संवारः इति प्रयुक्तमस्ति, अन्यत्र विवारः इति प्रयुक्तमस्ति। भेदः कुत्र ज्ञायते नाम, यदि विवारः चेत् अघोषः, घोषः नाम कम्पनम्। अत्र संवारः घोषः इति वर्तते, विवारः अघोषः इति लिखितमस्ति। घोषः इत्यस्य कम्पनम् इत्यर्थः। यदा संवारः भवति नाम तत्र स्पर्शः भवति, पिहितं भवति स्थानं, तदा घोषः कम्पनं जायते। उच्चार्य इति पश्यन्ति तदा किञ्चित् भेदं ज्ञातुं शक्नुमः। क इत्यस्य उच्चारणकाले कम्पनं नास्ति। भवन्तः हस्तं तत्र कण्ठस्य समीपं यदि स्थापयन्ति, क इत्यस्य उच्चारणकाले विशेषेण कम्पनं नास्ति। किन्तु ग, घ, ङ एतेषाम् उच्चारणकाले कम्पनम् अनुभूयते। हस्तं स्थापयित्वा यदि पश्यन्ति तत्र कम्पनम् अनुभूयते। अयमेव घोषः इति कथ्यते। संवारः नाम अत्र स्थानं अत्यन्तसमीपम् आगच्छति। तत्र कण्ठदेशे वायोः निर्गमनस्थानं यदस्ति उच्चारणकाले प्रायः ध्वनिपेटिकायां, तत्र अत्यन्तसामीप्यं भवति, अतः संवारः इति उच्यते। तदा कम्पनं जायते, अतः घोषः इति कथ्यते। तादृशध्वनिः एव नादः इति पदेन अभिधीयते। संवारः नाम सामीप्यं, घोषः कम्पनं, तादृशध्वनेः नादः इति नाम। एवं विवारः नाम तत्र दूरे भवति, यथा चित्रे किञ्चित् दर्शितं। स्पर्शः सामीप्यं न भवति, मध्ये स्थानं भवति, अतः विवारः। तस्मात् अघोषः, कम्पनं न भवति। क च इत्यादीनाम् उच्चारणकाले अघोषः, तत्र कम्पनम् अल्पं भवति। ग घ इत्यादीनाम् उच्चारणापेक्षया क ख इत्यनयोः उच्चारणकाले कम्पनं विशेषेण न अनुभूयते, अतः अघोषः इत्युक्तं। तादृशध्वनेः श्वासः इति नाम। एवञ्च वर्गस्य प्रथमः द्वितीयः वर्णः क ख च छ ट ठ त थ प फ वर्गस्य प्रथमद्वितीयवर्णौ श ष स जिह्वामूलीयः उपध्मानीयः, एतेषां विवारः श्वासः अघोषः, एते यत्नाः। वर्गस्य तृतीय चतुर्थ पंचमवर्णः ग घ ङ ज छ ञ इत्यादयः, पुनः ह य व र ल व, एतेषां संवारः नादः घोषः, एते यत्नाः। किमर्थम् एते बाह्याः इति कथ्यन्ते इति चेत्, अत्र आभ्यन्तरः इत्यनेन
मुखस्थाने विद्यमानानि स्थानानि उक्तानि आभ्यन्तरः यत्नः मुखस्थाने विद्यमानानि स्थानानि तत्र यत् या क्रिया भवति स्पर्शः ईषत् स्पर्शः इत्यादि सः आभ्यन्तरः यत्नः इत्यत्र स्वीकृतः एते विवारः श्वासः इत्यादयः तु वर्णोत्पत्तिकाले जायमानाः मुखात् बहिर्भूताः अतः एते बाह्याः यत्नाः इति स्वीक्रियन्ते आभ्यन्तरः यत्नः बाह्यः यत्नः इति अत्र विभागः कृतः आभ्यन्तरः नाम कण्ठादि स्थानानाम् उच्चारणार्थं यः यत्नः तत्र जिह्वायाः स्पर्शः इत्यादि सः आभ्यन्तरः यत्नः तस्मात् बहिर्भूतः उत्पत्तिकाले यः यत्नः जायते सः बाह्यः यत्नः इति विभागः कृतः अस्ति बाह्ययत्नेषु इतोपि तत्र द्वयं वर्तते अल्पप्राणः महाप्राणः इति क ग ङ एवं च ज ञ एते सर्वे अल्पप्राणाः तथैव य र ल व एतेपि अल्पप्राणाः वर्गस्य द्वितीयः चतुर्थः ख घ छ झ एते महाप्राणाः एवं श ष स ह एतेपि महाप्राणाः अत्र अधिकः वायुः निर्गच्छति अल्प महाप्राणः नाम अधिकः वायुः निर्गच्छति अतः महाप्राणः अल्पप्राणः अल्पः वायुः निर्गच्छति अतः अल्पप्राणः अस्तु एवञ्च एते बाह्यप्रयत्नाः विवारः संवारः श्वासः नादः घोषः अघोषः अल्पप्राणः महाप्राणः एते बाह्ययत्नाः किमर्थम् एते अपेक्षिताः व्याकरणे इति अग्रे वयं जानीमः व्याकरणसूत्राणाम् अध्ययनकाले एतेषां किं प्रयोजनं व्याकरणे इति वयं पठामः इदं सर्वं मया किमर्थम् उच्यमानमस्ति इदानीं सवर्णम् इति विषयः आरब्धः सवर्णम् इति एका संज्ञा अस्ति सवर्णसंज्ञायाः अध्ययनकाले वर्णाः के वर्तन्ते वर्णानाम् उच्चारणं कथं तत्सम्बद्ध यत्नाः के इत्येते विषयाः ज्ञातव्याः अतः तत्सम्बद्ध विषयाः सामान्यतया निरूपिताः अस्तु एवञ्च ओम उच्चारणविषये व्याकरणे चर्चा अस्ति वा इति प्रश्नः अस्ति नास्ति नाम उच्चारणविषये विशेषेण चर्चा व्याकरणशास्त्रे न भवति केचन विषयाः एते विषयाः किमर्थं चर्चिताः नाम सवर्णसंज्ञा संज्ञायाः अवगमनार्थम् एते विषयाः अपेक्षिताः अतः एव चर्चिताः अन्यथा उच्चारणसम्बद्धतया यतः उच्चारणं वेदे अत्यन्तं प्रधानम् अतः तत्सम्बद्धग्रन्थाः प्रातिशाख्यं शिक्षा एतादृशग्रन्थेषु उच्चारणविषये चर्चा भवति अतः एव ब्रह्म इत्यादि विषयेपि अत्र चर्चा नास्ति प्रातिशाख्ये तद्विषये चर्चा भवति किञ्च साक्षात् व्याकरणे उच्चारणसम्बद्धविषयाः न सन्ति एतान् विषयान् विहाय अत्रापि सर्वे विषयाः न उक्ताः आपाततया यावान् विषयः अपेक्षितः सवर्णसंज्ञायाः अवगमनार्थं यावान् विषयः अपेक्षितः तावानेव विषयः सिद्धान्तकौमुद्याम् उल्लिखितः वस्तुतः बहवः विषयाः सन्ति अत्र तत्सर्वम् अत्र न उक्तम् अस्तु इदानीं किं कुर्मः पुनः सिद्धान्तकौमुदीं पश्यामः ग्रन्थे किमस्ति इति पश्यामः तेन किमर्थम् इदं पठितम् इति अवगम्यते अस्माभिः गतपाठे एतावत्पर्यन्तं पठितं तेषां ह्रस्वाभावात् एतावत् दृष्टम् किं वर्तते अत्र वर्णाः कति सन्ति तत्र वर्णानां भेदाः अकारस्य 18 भेदाः वर्तन्ते इकारस्य 18 एचां 12 इत्यादि विषयाः पूर्वम् अस्माभिः दृष्टाः अग्रिमसूत्रमस्ति तुल्यास्य प्रयत्नं सवर्णम् इदं सवर्णसंज्ञा विधायकं सूत्रम् पदद्वयं वर्तते तुल्यास्य प्रयत्नं सवर्णम् इति अत्र आस्य प्रयत्न इति पदद्वयम् उपयुक्तम्
आस्य इत्यस्य आस्यं नाम मुखम् इत्यर्थः, किन्तु अत्र केवलं मुखम् इति अर्थः न, मुखे विद्यमानानि स्थानानि इत्यर्थः। मुखे विद्यमानानि स्थानानि कानि? कण्ठः, तालु, मूर्धा इत्यादीनि स्थानानि। एतानि स्थानानि आस्यपदेन कथ्यन्ते। द्वितीयं पदं प्रयत्नः इत्यस्ति। प्रयत्नः नाम आभ्यन्तरयत्नः। यत्नः द्विधा इत्युक्तम्, आभ्यन्तरः यत्नः, बाह्यः यत्नः इति। तत्र आभ्यन्तरः यत्नः प्रयत्नः इति कथ्यते। अतः प्रयत्नः इति पदेन आभ्यन्तरयत्नस्य स्वीकारः। एवञ्च किम् उच्यते अनेन सूत्रेण इति चेत्, ताल्वादिस्थानं, कण्ठः, तालु इत्यादि स्थानानि, ताल्वादिस्थानम् आभ्यन्तरः यत्नः, यस्य वर्णस्य, इदानीं वर्णद्वयं स्वीकुर्मः। पुनः अहं तत्र अत्रैव एकवारं पश्यामः। इदानीं ककारः वर्तते, क पुनः ख। अनयोः आभ्यन्तरः यत्नः कः? स्पृष्टयत्नः। स्थानं किं? कण्ठः। अतः क ख अनयोः द्वयोः स्थानं कण्ठः, अर्थात् स्थानं समानं वर्तते द्वयोः अपि। पुनः यत्नः, आभ्यन्तरयत्नः, स्पृष्टयत्नः, अतः प्रयत्नः अपि समानः। द्वयोः वर्णयोः, क ख अनयोः वर्णयोः स्थानं प्रयत्नः, उभौ अपि समानौ। अतः किं स्वीक्रियते? यस्य वर्णस्य, उदाहरणार्थं ककारस्य स्थानं प्रयत्नः च येन वर्णेन समानं, येन वर्णेन तुल्यम्। अस्मिन् उदाहरणे खकारेण तुल्यमस्ति। ककारस्य, अल्पप्राणककारस्य स्थानं प्रयत्नः खकारेण तुल्यं वर्तते। अतः अनयोः परस्परं सवर्णसंज्ञा अस्ति। अर्थात् ककारस्य खकारः सवर्णं, खकारस्य ककारः सवर्णं, परस्परं सवर्णम्। एवमेव ककारस्य गकारः सवर्णं भवति उत न इति प्रश्ने किं द्रष्टव्यम् अस्माभिः? उच्चारणस्थानं प्रयत्नः च द्रष्टव्यः। उच्चारणस्थानं द्वयोः समानं, प्रयत्नः उभयोः समानः वर्तते। अतः ककारस्य गकारः सवर्णम्, एवं गकारस्य ककारः सवर्णम्। किन्तु ककारस्य यकारः सवर्णं वा? सवर्णम् अथवा अन्यत् स्वीकुर्मः, चकारं स्वीकुर्मः। चकारस्य यकारः सवर्णं भवति उत न इति प्रश्ने चकारस्य स्थानं किम्? ईचूयशानां तालु इत्युक्तम्। चकारस्य उच्चारणस्थानं तालु। यकारस्य उच्चारणस्थानं किं? तस्यापि तालु एव। एवञ्च उच्चारणस्थानं समानमस्ति, किन्तु प्रयत्नः समानः नास्ति। चकारस्य स्पृष्टयत्नः, यकारस्य ईषत् स्पृष्टयत्नः। अतः स्थानं समानं चेदपि यत्नः समानः नास्ति इत्यतः चकारस्य यकारः न सवर्णम्, एवमेव यकारस्य चकारः न सवर्णम्। अस्तु, अतः सवर्णम् इति वक्तुं किं भवेत्? द्वयोः वर्णयोः उच्चारणस्थानं समानं भवेत्, पुनः आभ्यन्तरः यत्नः समानः भवेत्।
तदा परस्परं तयोः सवर्णसंज्ञा भवति। यथा ककारस्य खकारः सवर्णम् एवं खकारस्य ककारः सवर्णम्, किन्तु चकारस्य यकारः सवर्णं न। किमर्थं सवर्णं न? चकारस्य यकारस्य च उच्चारणस्थानं समानं चेदपि प्रयत्नः समानः नास्ति, अतः सवर्णसंज्ञा न भवति। इदानीं पृच्छामि, भवन्तः उत्तरं वदन्तु, उल्लिख्य वदन्तु। सवर्णं भवति उत न इति भवन्तः वदन्तु। टकारस्य ढकारः सवर्णं भवति उत न? उल्लिख्य उत्तरं वदन्तु। सम्यक्, सर्वैः समानम् उत्तरं दत्तं। भवति सवर्णम् इति उत्तरं दत्तं। सम्यक्, टकारस्य ढकारः सवर्णं भवति। इदानीं किञ्चित् क्लेशम् उत्पादयामि, पश्यामः। तकारस्य नकारः सवर्णं भवति उत न? अत्र उभयथा उत्तरम् आगतं। केचन यस् इति उक्तवन्तः, केचन न इति उक्तवन्तः। किमर्थं न इति उक्तवन्तः प्रायः अहमेव वदामि। किमर्थं न इति उक्तम् इति चेत्, तत्र नासिका स्थानं तकारस्य दन्तः एव, दन्तमात्रं स्थानमस्ति। नकारस्य दन्तः नासिका इति स्थानद्वयं वर्तते। अतः उच्चारणस्थानं समानं नास्ति, तस्मात् सवर्णं न इति बहुभिः न इत्युक्तम्। सम्यगेव, किन्तु अत्र सूत्रे किमस्ति इति चेत्, अत्र कश्चन विशेषः अस्ति। सूत्रे आस्यम् इति पदं प्रयुक्तम्। आस्यम् इत्यस्य सामान्यतया मया मुखम् इति उत्तरं दत्तम्। ओष्ठात् आरभ्य, ओष्ठात् प्रभृति प्राक् काकलकात् इति एकं वाक्यं भाष्ये प्रयुक्तम्। ओष्ठादारभ्य काकलकः नाम अत्र किञ्चित् कण्ठे कश्चन उन्नतभागः अस्ति। यदि स्पृशन्ति कश्चन उन्नतभागः लभ्यते, सः भागः काकलक, काकलकः इति उच्यते। ओष्ठादारभ्य काकलकपर्यन्तं, प्राक् काकलकात् तावत्पर्यन्तं यः भागः, सः भागः आस्यपदेन कथ्यते। ओष्ठात् आरभ्य प्राक् काकलकात् यः भागः, सः आस्यपदेन कथ्यते। सूत्रे तुल्यास्य प्रयत्नं सवर्णम् इति सवर्णसंज्ञाविधायकं सूत्रं। तत्र आस्यपदस्य कः अर्थः इति प्रश्ने ओष्ठादारभ्य प्राक् काकलकात् इति उत्तरम्। अतः नासिका आस्ये न अन्तर्भवति, ओष्ठादारभ्य एवञ्च ततः उपरि वर्तते। अतः नासिका आस्ये न अन्तर्भवति। तस्मात् सवर्णसंज्ञायाः विषये चर्चाकाले नासिकास्थानम्, उदाहरणार्थं नकारस्य नासिकास्थानम् अधिकं चेदपि सवर्णसंज्ञायां कोऽपि भेदः नास्ति। किमर्थं? तुल्य आस्य प्रयत्नम्, आस्यम् इत्यनेन नासिकां विहाय अन्यानि स्थानानि एव स्वीकर्तव्यानि। आस्यपदेन नासिकास्थानं विहाय अन्यान्येव कण्ठः, तालु, मूर्धा इत्यादि स्थानानि एव स्वीकर्तव्यानि। अतः तकारस्य नकारस्य च स्थानम् अर्थात् आस्यस्थानं समानम्। तकारस्य नकारस्य च आस्यस्थानं समानं। नासिका अस्ति अधिका, किन्तु नासिका आस्ये न अन्तर्भवति। अतः तकारस्य नकारस्य आस्यस्थानं समानं, प्रयत्नः समानः। तस्मात् तकारस्य नकारः सवर्णमेव।
अस्तु। एवमेव अन्येषां वर्णानां विषयेपि पकारस्य मकारः सवर्णं भवत्येव। किमर्थं? मकारस्य नासिकास्थानम् अधिकम् अस्ति चेदपि आस्यम् इत्यत्र सूत्रे तुल्यास्य प्रयत्नं सवर्णम् इत्यस्ति। आस्य पदेन नासिकायाः ग्रहणं न भवति। नासिकां विहाय अन्यानि स्थानान्येव स्वीक्रियन्ते। अतः तत्तु पकारस्य मकारस्य समानमेव अस्ति। अतः सवर्णसंज्ञा वर्तते। इदानीं पुनः प्रश्नः, छकारस्य ञकारस्य सवर्णसंज्ञा अस्ति उत न? छ ञ। सर्वैः अपि इदानीं समानम् उत्तरं दत्तम्। आम् अस्ति, सवर्णसंज्ञा वर्तते इत्येवम् उत्तरं दत्तं। सम्यक्। छकारस्य ञकारः सवर्णं, ञकारस्य छकारः परस्परं, छकारस्य ञकारः ञकारस्य छकारः परस्परं सवर्णम्। इदानीम् इकारस्य उकारः इ उ अनयोः सवर्णसंज्ञा अस्ति उत न? अत्र केचन अस्ति इति उक्तवन्तः, केचन न इति उक्तवन्तः। किमर्थम् अस्ति इति उक्तवन्तः? इदानीं प्रथमं पश्यामः। इकारस्य उच्चारणस्थानं किम्? इत्वेषाणां तालु। उकारस्य उच्चारणस्थानं किम्? उपूपध्मानीयानाम् ओष्ठौ। अतः इकारस्य उकारस्य च उच्चारणस्थानं समानमस्ति वा? नास्ति। इकारस्य उच्चारणस्थानं तालु, उकारस्य उच्चारणस्थानं ओष्ठौ। अतः उच्चारणस्थानं समानं नास्ति। यत्नः समानः अस्ति, उभयोः अपि विवृतयत्नः। यत्नः समानः अस्ति, स्थानं समानं नास्ति। अतः इकारस्य उकारः सवर्णं न, उकारस्य इकारः अपि सवर्णं न। स्थानं यत्नः द्वयोः अपि साम्यम् अपेक्षितं। समानस्थानं भवेत्, समानः यत्नः भवेत्, तदा एव सवर्णसंज्ञा लभ्यते। अस्तु। इदानीम् इकारस्य शकारस्य, इकारः शकारः तालव्यशकारः, अनयोः सवर्णसंज्ञा अस्ति उत न? अत्र अपि मतभेदाः दृश्यन्ते। केचन अस्ति इति उक्तवन्तः, केचन नास्ति इति उक्तवन्तः। अत्र इ इत्यनेन सर्वे भेदाः स्वीकरणीयाः वा इति प्रश्नः कृतः केनचित्। सर्वे इ इत्यनेन दीर्घः इकारः, प्लुतः इकारः सर्वेपि, केवलम् अष्टादशभेदाः अपि स्वीक्रियन्ते। इदानीं नास्ति इति लिखितं, सवर्णसंज्ञा नास्ति इति केचन लिखितवन्तः। पश्यामः। इकारस्य उच्चारणस्थानं किम्? इतूयशानां तालु। शकारस्य उच्चारणस्थानं किम्? अस्यापि इतूयशानां तालु। एवञ्च द्वयोः अपि उच्चारणस्थानं समानं, तालु एव। आभ्यन्तरः यत्नः कः? शकारस्यापि विवृतयत्नः, इकारस्यापि विवृतयत्नः। यत्नः अपि समानः अस्ति, स्थानमपि समानमस्ति। अतः सूत्ररीत्या सवर्णसंज्ञा अस्ति एव। इकारस्य
शकारः सवर्णं शकारस्य इकारः सवर्णं न इति यदि ज्ञात्वा कैश्चित् लिखितं तर्हि सम्यक् वस्तुतः न किमर्थं न इति इतोपि वयम् अग्रे पठामः अन्यत् सूत्रमस्ति न इति वक्तुं यत् सूत्रम् अस्माभिः एतावता पठितं तेन सूत्रेण तु सवर्णसंज्ञा अस्त्येव इकारस्य शकारः सवर्णम् इत्येव वक्तव्यम् अग्रिमसूत्रेण न इति उच्यते किन्तु अग्रिमसूत्रं वयं न पठितवन्तः अतः किम् अस्ति इति वयं न जानीमः अतः इदानीं सवर्णसंज्ञा अस्ति वा इति प्रश्नं करोमि अस्ति इत्येव उत्तरं भवति अनेन सूत्रेण तु अस्त्येव अस्तु ततः परम् अन्यदेकं पृच्छामि इदानीम् अकारः ह्रस्वः अकारः पुनः दीर्घः आ अनयोः प्रक्रियाकाले सवर्णसंज्ञा अस्ति वा नास्ति वा प्रश्नं सम्यक् शृण्वन्तु आ अनयोः प्रक्रियाकाले प्रयोगे न प्रक्रियाकाले सवर्णसंज्ञा अस्ति उत न इति प्रश्नः अत्र बहुभिः अस्ति इति उक्तं केनचित् न इति लिखितं मया तदा किम् उक्तं ह्रस्व अकारस्य प्रक्रियाकाले कः प्रयत्नः विवृतः विवृतं विवृतयत्नः इत्युक्तं प्रयोगकाले संवृतम् अतः एव प्रयोगे इति लिखितमस्ति प्रयोगे संवृतं प्रक्रियायां तु विवृतमेव अतः अत्रापि अ इति योजनीयं भवति अत्रापि एकः अकारः अस्ति एवञ्च प्रयोगे विवृतमेव आकारस्य तु सर्वदा विवृतमेव उच्चारणस्थानम् उभयोः अपि कण्ठः अतः उच्चारणस्थानं समानमस्ति प्रक्रियाकाले यत्नः अपि समानः प्रक्रियाकाले द्वयोः अपि यत्नः समानः अतः अकारस्य आकारः सवर्णम् आकारस्य अकारः सवर्णं कदा प्रक्रियाकाले अस्तु ऋकारस्य षकारस्य अयं द्वितीयः इदानीं ष ऋकारस्य षकारस्य अनयोः सावर्ण्यम् अस्ति उत न इदानीं सर्वैरपि अस्ति इत्येव लिखितम् उत्तमम् ऋकारस्य षकारस्य च सवर्णसंज्ञा अस्ति सम्यक् उच्चारणस्थानं द्वयोः अपि मूर्धा प्रयत्नः उभयोः अपि विवृतयत्नः अतः षकारस्य ऋकारः सवर्णं ऋकारस्य षकारः सवर्णम् अस्तु मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।